ନମସ୍କାର, ସୁପ୍ରଭାତ। ଆସନ୍ତୁ, ଏ ସୁନ୍ଦର ଦିନଟିକୁ ଆରମ୍ଭ କରିବା ଭଗବାନଙ୍କ ନାମ ନେଇ ଏବଂ ତାପରେ ସୂର୍ଯ୍ୟ ନମସ୍କାର ଅଭ୍ୟାସ କରିବା, because every day is new hope, new beginning and new door. Let us start with chanting of prayer. ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। सूर्य नमस्कार। ॐ मित्राय नमः, ॐ रवे नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पूष्णे नमः, हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः। ॐ मित्राय नमः, ॐ रवे नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पूष्णे नमः, हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः। ॐ मित्राय नमः, रवे नमः, सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पूष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः। ॐ मित्राय नमः, ॐ रवे नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पूष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः। ॐ मित्राय नमः, ॐ रवे नमः, सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पूष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मारीचे नमः, ॐ आदित्याय नमः, ॐ सावित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः। ॐ मित्राय नमः, रवे नमः, ॐ सूर्याय नमः, भानवे नमः, खगाय नमः, ॐ पूष्णे नमः, हिरण्यगर्भाय नमः, मारीचे नमः, आदित्याय नमः, सावित्रे नमः, अर्काय नमः, ॐ भास्कराय नमः। शान्तिपाठ। ॐ देव शान्ति, अन्तरिक्ष शान्ति, पृथिवी शान्ति, रापः शान्ति, रोषधयो शान्ति, वनस्पतयो शान्ति, विश्वदेव शान्ति, ब्रह्म शान्ति, सर्वं शान्ति, शान्तिदेव।